उपनिषदः अथ चतुरशीतितमोऽध्यायः 84th chapter श्रीशुक उवाच तत्रापृता सुबलपुत्र्यतयाज्ञसेनी माधव्यदक्षिति पपत्न्य उत स्वगोप्यः कृष्णेऽखिलात्मनिहरौ प्रणयानुबन्धम् विसित्युरलमश्रुकलाकुलाक्ष्यः सर्वाविसिस्नुरलमाश्रुकलाकुलाक्ष्यः सर्वाविसिस्नुः अलमश्रुकलाकुलाक्ष्यः सम्भाषणमानासु स्त्रीभिः स्त्रीषु नृभिर्नृषु मुनयस्तत्र कृष्णरामदिदृक्षया द्वैपायनो नारदश्च च्यवनो देवलोसितः विश्वामित्रः शतानन्दो भरद्वाजोऽथ गौतमः द्वैपायनो नारदश्च च्यवनो देवलोसितः विश्वामित्रः शतानन्दो भरद्वाजोऽथ गौतमः शिष्यो भगवान् वसिष्ठो गालवो भृगुः भगवान् वसिष्ठो गालवो भृगुः रामस्य भगवान् वसिष्ठो गालवो भृगुः कश्यपोत्रिश्च मार्कण्डेयो बृहस्पतिः रामस्य शिष्यो भगवान् वसिष्ठो गालवो भृगुः कश्यपो मार्कण्डेयो बृहस्पतिः वितश्चैकतश्च ब्रह्मपुत्रास्तथा गिराः भगवतो याज्ञवल्क्यश्च वामदेवादयो परे
सहसोत्थाय प्रागासीना नृपादयः तान् दृष्ट्वा सहसोत्थाय प्रागासीना नृपादयः तान् दृष्ट्वा सहसोत्थाय प्रागासीना नृपादयः पाण्डवा कृष्णरामौ च प्रणेमुर्विश्ववन्दितान् पाण्डवा कृष्णरामौ च प्रणेमुर्विश्ववन्दितान् पाण्डवा कृष्णरामौ च प्रणेमुर्विश्ववन्दितान् तान् दृष्ट्वा सहसोत्थाय प्रागासीना नृपादयः पाण्डवा कृष्णरामौ च प्रणेमुर्विश्ववन्दितान् नर्चुर्यथा सर्वे सह रामोचितोर्चयत् पागतासन पादार्घ्यमाल्यधूपानुलेपनैः तानानर्चुर्यथा सर्वे रामोऽच्युतोऽर्चयत् स्वागतासनपाद्यार्घ्यमाल्यधूपानुलेपनैः उवाच सुखमासीनान् भगवान् धर्मगुप्तनुः वाचसतमासीनान् भगवान् धर्मगुप्तनुः वाचसतमासीनान् भगवान् धर्मगुप्तनुः तस्य मगतो यत वाचोऽनुशृण्वतः उवाच सुखमासीनान् भगवान् धर्मगुप्तनुः सदसस्तस्य महतो यत वाचो न शृण्वतः भगवानुवाच श्रीभगवानुवाच अहो वयं जन्मभृतो लब्धं काष्ठेन तत्फलम् अहो वयं जन्मभृतो लब्धं काष्ठेन तत्फलम् अहो वयं जन्मभृतो लब्धं काष्ठेन तत्फलम् देवानामपि दुष्प्रापं यद्योगेश्वर दर्शनम् देवानामपि दुष्प्रापं यद्योगेश्वर दर्शनम् देवानामपि दुष्प्रापं यद्योगेश्वर दर्शनम् श्रीभगवानुवाच अहो वयं जन्मभृतो लब्धं काष्ठेन तत्फलम् देवानामपि दुष्प्रापं यद्योगेश्वर दर्शनम् तपसां नृणामाचार्यान् देवचक्षुषा स्वल्पतपसां नृणामाचार्यान् देवचक्षुषा स्वल्पतपसां नृणामाचार्यान् देवचक्षुषा स्पर्शनः प्रश्न प्रह्वपादार्चनादिकम् किं स्वल्पतपसां नृणामाचार्यान् देवचक्षुषा दर्शनस्पर्शनप्रश्नप्रह्वपादार्चनादिकम् मयानि तीर्थानि न देवा मृच्छिलामयाः मयानि तीर्थानि न देवा मृच्छिलामयाः मयानि तीर्थानि न देवा मृच्छिलामयाः तिरुकालेन दर्शनादेव साधवः तिरुकालेन दर्शनादेव साधवः तिरुकालेन दर्शनादेव साधवः नह्यं मयानि तीर्थानि न देवा मृच्छिलामयाः ते पुनन्तिरुकालेन दर्शनादेव साधवः न सूर्यो न च चन्द्रतारका न भूर्जलं खं श्वसनोऽथ वाङ्मनः
उपासिता भेदकृतो हरन्त्यगं विपश्चितो घ्नन्ति मुहूर्तसेवया उपासिता भेदकृतो हरन्त्यगं विपश्चितो घ्नन्ति मुहूर्तसेवया उपासिता भेदकृतो हरन्त्यगं विपश्चितो घ्नन्ति मुहूर्तसेवया नाग्निर्न सूर्यो न चन्द्रतारका न भूर्जलं कं श्वसनोऽथवाङ्मनः उपासिता भेदकृतो हरन्त्यगं विपश्चितो घ्नन्ति मुहूर्तसेवया बुद्धिः कुनिपे त्रिधातुके स्वधी कलत्रादिशुभौ मयुज्यति धातुके कलत्रादिशुभौ मयुज्यति कलत्रादिशुभौ मयुज्यति बुद्धिः सलिलेन कर्हि चिज्जनेषु अभिज्ञेषु स एव गोखरः यस्यात्मबुद्धिर्गुणपे त्रिधातुके स्वधी कलत्रादिशुभौ मयुज्यति यद्वेदबुद्धिर्सलिलेन कर्हि जनेषु मतिज्ञेषु स एव गोखरः श्रीशुक उवाच नितमेथं भगवतः कृष्णस्य कुण्ठमेधसः पशोदुरन्वयं विप्राः तूष्णीमासन् भ्रमद्धियः पशोदुरन्वयं विप्राः तूष्णीमासन् भ्रमद्धियः पशोदुरन्वयं विप्राः तूष्णीमासन् भ्रमद्धियः श्रीशुक उवाच निशम्येऽर्थं भगवतः कृष्णस्य कुण्ठमेधसः पशोदुरन्वयं विप्राः तूष्णीमासन् भ्रमद्धियः दृश्य मुनय ईश्वरस्येषितव्यता जनसंग्रह इत्यूचुः स्मयन्तस्तं जगद्गुरुम् चिरं विमृश्य मुनय ईश्वरस्येषितव्यताम् जनसंग्रह इत्यूचुः स्मयन्तस्तं जगद्गुरुम् मुनय ऊचुः मायया तत्त्वविदुत्तमा वयम् विमोहिता विश्वसिजामधीश्वराः गव्यायति गूढ ईहया महो विचित्रं भगवद्विचेष्टितम् मुनयोचुः यन्मायया तत्त्वविदुत्तमा वयम् विमोहिता विश्वसिजामधीश्वराः यदीशितमप्यायति गूढईहया विचित्रं भगवद्विचेष्टितम् एतद्बहुधैक आत्मना सुदत्यवत्यत्ति न बध्यते यथा भूमैर्हि भूमिर्बहुनामरूपिणी अहो विभूम्नश्चरितं विडम्बनम्
विभोनश्चरितम् विडम्बनम् विभोनश्चरितम् विडम्बनम् अनीहये तद्बहुदैव आत्मना सुरत्यवद्यग्निन बध्यते यथा बहुना रूपिणी विभोनश्चरितम् विडम्बनम् अथापि काले स्वजनाभिगुप्तये अथापि काले स्वजनाभिगुप्तये अथापि स्वजनाभिगुप्तये विभक्ति सत्त्वं खलनिग्रहाय च विभर्सितत्वं खलनिग्रहाय च विभर्सितत्वं खलनिग्रहाय च स्वलीलया वेदपथं सनातनम् स्वलीलया वेदपथं सनातनम् स्वलीलया वेदपथं सनातनम् वर्णाश्रमात्मा पुरुषः परो भवान् वर्णाश्रमात्मा पुरुषः परो भवान् वर्णाश्रमात्मा पुरुषः परो भवान् अथापि काले स्वजनाभिगुप्तये विवर्जितत्वं खलनिग्रहाय च स्वलीलया वेदपथं सनातनम् वर्णाश्रमात्मा पुरुषः परो भवान् ब्रह्मते हृदयं शुक्लं तपस्वाध्याय संयमैः ब्रह्मणे हृदयं तपस्वाध्याय संयमैः ब्रह्मणे हृदयं शुक्लं तपस्वाध्याय संयमैः तत्रोपलब्धं सद्व्यक्तम् अव्यक्तं च ततः परम् यत्रोपलब्धं सद्व्यक्तम् अव्यक्तं च ततः परम् यत्रोपलब्धं सद्व्यक्तम् अव्यक्तं च ततः परम् ब्रह्मते हृदयं शुक्लं तपस्वाध्याय संयमैः यत्रोपलब्धं सद्व्यक्तम् अव्यक्तं च ततः परम् ब्रह्मकुलं ब्रह्मन् शास्त्रयोनेस्तु अमात्मनः सभागयसि सद्धामदब्रह्मण्याग्रणीर्भवान् सभागयसि सद्धामदब्रह्मण्याग्रणीर्भवान् सभागयसि सद्धामदब्रह्मण्याग्रणीर्भवान् तस्मात् ब्रह्मकुलं ब्रह्मन् शास्त्रयोनेस्तु अमात्मनः सभागयसि सद्धामदब्रह्मण्याग्रणीर्भवान् अद्यनो जन्म साफल्यं विद्यायास्तपसो दृशः यनो जन्म साफल्यं विद्यायास्तपसो दृशः अद्यनो जन्म साफल्यं विद्यायास्तपसो दृशः गम्य सद्गत्याय दन्तः श्रेयसां परः त्वया संगम्य सद्गत्यादिदन्तश्रेयसां परः त्वया संगम्य सद्गत्यादिदन्तश्रेयसां परः अद्य नो जन्म साफल्यं विद्यायास्तपसो दृशः त्वया संगम्य सद्गत्यादिदन्तश्रेयसां परः नमस्तस्मै भगवते कृष्णाय कुण्ठमेधसे नमस्तस्मै भगवते कृष्णाय कुण्ठमेधसे नमस्तस्मै भगवते कृष्णाय कुण्ठमेधसे स्वयोगमाय याचन्न महिम्ने परमात्मने स्वयोगमायया चन्नमहिम्ने परमात्मने स्वयोगमायया चन्नमहिम्ने परमात्मने नमस्तस्मै भगवते कृष्णाय कुण्ठमेधसे स्वयोगमायया चन्नमहिम्ने परमात्मने नयं विदन्त्यमी भूपा नयं विदन्त्यमी भूपा एका नामाश्च वृष्णयः मायाजवनिका छन्नमात्मानं कालमीश्वरम् मायाजवनिकाच्छन्नमात्मानं कालमीश्वरम् मायाजवनिकाच्छन्नमात्मानं कालमीश्वरम् नयं
विष्णयः मायाजगनिकाञ्चन्नमात्मानं कालमीश्वरम् यथासयानः पुरुष आत्मानं गुणतत्पदृक् आत्मानं गुणतत्पदृक् आत्मानं गुणतत्पदृक् नाममात्रेन्द्रियाभातं न वेदरहितं परम् नाममात्रेन्द्रियाभातं न वेदरहितं परम् नाममात्रेन्द्रियाभातं न वेदरहितं परम् यथा शयानं पुरुषात्मानं गुणतत्पदृक् नाममात्रेन्द्रियाभातं वेदरहितं परम् एवं त्वा नाममात्रेषु विषयेषु इन्द्रिये हया एवं त्वा नाममात्रेषु इन्द्रिये हया मायया विभ्रमच्चित्तो न वेदस्प्रत्युपप्लवात् मायया विभ्रमच्चित्तो न वेदस्प्रत्युपप्लवात् मायया विभ्रमच्चित्तो मायया विभ्रमच्चित्तो न प्रत्याद्यते ददृशमाङ्घ्रिमघौगमर्षतीर्थास्पदं हृदि कृतं सुविपक्वयोगैः उत्थितभक्त्युपहताशय जीवकोशा भवद्गतिमतो न गृहाण भक्तान् भक्त्युपहताशयजीवकोशा उवाच ज्ञाप्य दाशार्हं धृतराष्ट्रं युधिष्ठिरम् आदर्शेषु आश्रमान् गन्तुं मुनयो दधिरे मनः आदर्शे स्वाश्रमां मुनयो दधिरे मनः तद्वीक्ष्यतानुपव्रज्य वसुदेवो महायशाः प्रणम्य च उपसङ्गृह्य बभाषेदं सुयन्त्रितः तद्वीक्षतानुपव्रज्य वसुदेवो महायशाः प्रणम्य च उपसङ्गृह्य बभाषेदं सुयन्त्रितः वसुदेव उवाच नमो वः सर्वदेवेभ्यः ऋषयः श्रोतुमर्हत नमो वः सर्वदेवेभ्यः श्रोतुमर्हत कर्मणा कर्म निर्हारो यथा स्यानस्तदुच्यता कर्मणा कर्म निर्हारो यथा स्यानस्तदुच्यता कर्मणा कर्म निर्हारो यथा स्यानस्तदुच्यता वसुदेव उवाच
हरये नमः श्री हरे नमः गोपिका जीवनस्मरणं गोविन्दा